च दृश्यसाधनानि दृश्यसाधनानां सर्वोत्तमं साधनं वर्तते श्यामफलकं शब्दानां विग्रहः सन्धिः समासः विभक्तिप्रयोगः इत्यादीनां सर्वत्र उपयोगः सुमहान् वर्तते। अतः साधनमिदं यथासम्भवं प्रयुञ्जीत। श्यामफलके वर्णचित्रं रेखाचित्रं चित्रणम् इति कृत्वा व्याकरणतत्त्वानि अवगमेत्। वर्णचित्रस्य प्रयोगः विविधरूपेण भवितुमर्हते। सूत्राणि नियमान् अक्षराणां संयोगः पदच्छेदः विभक्तयः धातूनां प्रयोगः उपसर्गाणां विवरणम् अव्ययानि बहवो विषया वर्णचित्रद्वारा चित्रयितुं योग्याः। चित्रं रेखाचित्रं सूचकचित्राण्यपि पूर्वोक्तरीत्या प्रयोगिता भजन्ते। चित्रविस्तारकः चित्रं विस्तृतरूपेण प्रतिबिम्बयते। अनेन यन्त्रेण वर्णचित्रं रेखाचित्रं सूचकचित्रादिकं विस्तृताकारेण दृष्टिपथमायाते। वस्त्रफलकं विशेषवस्त्रेण निर्मितं भवते। अत्र पूर्वमेव अध्यापकः व्याकरणतत्त्वानि विलिख्य कक्षायां यथावसरं प्रयोक्तुं शक्नुयात्। चित्रप्रकाशकः उपयोगी शिक्षणपदार्थः चित्रपटिका चित्रपत्रञ्चानेन प्रतिबिम्बते भवतः। चित्रपटिकायां चित्रपत्रे वा विभिन्नरूपेण व्याकरणनियमानां सूत्राणां संयुक्ताक्षराणां सन्धि समास उपसर्गाणां शब्दानां धातूनां च लेखनं सम्भवते। चित्राणि च चित्रितानि भवन्ते येन प्रत्यक्षविधिना अर्थबोधः सौलभ्येन जायते। संस्कृतशिक्षणे प्रस्तावनायां विषयबोधने च प्रधानतया चित्राणां प्रयोगः कर्तुं शक्यते। महापुरुषाणां नेतॄणां पशुपक्षिणां वस्तूनां प्राकृतिकदृश्यानाम् ऐतिहासिकभावनानां च चित्राणि उपयुक्तानि स्युः। प्रदर्शनी संस्कृतशिक्षण प्राकृतिकदृश्यानि यात्रावर्णनम् उत्सवाश्च प्रदर्शयितुं शक्यते। भाषायाः साहित्यस्य च शिक्षणे एतदत्यन्तमुपकारकं भवते। प्रतिकृति आदि साधनानां निर्माणे छात्राणामपि सहभागिता स्यात् तर्हि तेषां ज्ञानं वर्धेत। छ दृश्यश्रव्यसाधनानि एकं दूरदर्शनं दृश्यश्रव्यसाधनेषु प्रमुखं साधनं दूरदर्शनं वर्तते। श्रव्यसाधनद्वारा श्रोत्रेन्द्रियमेकमेव विषयग्रहणं करोति। दृश्यश्रव्यसाधनेन श्रोत्रेन्द्रियं नयनेन्द्रियं च विषयग्रहणं कुरुतः। अतः श्रव्यसाधनानाम् अपेक्षया दृश्यश्रव्यसाधनानां कृते अत्यधिकं महत्त्वमस्ति। दूरदर्शनस्य कृते दैनन्दिनशिक्षाजीवने महत्त्वपूर्णस्थानमस्ति। संस्कृतकार्यक्रमाणाम् अवलोकनेन छात्राः वाक्यरचनाम् उच्चारणतत्त्वं नवशब्दज्ञानम् अभिनयकौशलं रसानुभूतिं ज्ञानम् आनन्दं च सम्यक्तया प्राप्तुं शक्यते। अनेन साधनेन अतिक्लिष्टान् अंशान् अतिसरलतया अध्यापयितुं शक्यते। अनेनाधीता अंशा आजीवनपर्यन्तं स्मृतिपथे भवेयुः। द्वे चलचित्राणि माध्यमेनापि स्पष्टये चारणं पठने वैविध्यं भाषणकौशलम् अभिनयकौशलम् इत्यादीन् अंशान् एभिः अध्यापयितुं शक्यते। एतेषां चलचित्राणां द्वारा संस्कृतभाषायाः महत्त्वं भारतीयानाम् आचारविशेषान् रूपकाणि च सम्यक्तया प्रदर्शयितुं शक्यते। त्रीणि नाटकानि संस्कृतशिक्षणे नाटकस्यापि महत्त्वमस्ति। मुद्राराक्षसम् अभिज्ञानशाकुन्तलम् इत्यादीनि अनेकानि नाटकानि रङ्गमञ्चे अभिनेतुं शक्यन्ते। वाचिकः आङ्गिकः सात्विकः आहार्यश्चेति चतुर्विधः अभिनयः वर्तते। अभिनयस्य दर्शनेन आरोहावरोहपूर्वक भाषणस्य श्रवणेन च छात्राः भाषाप्रयोगं जानन्ति। चत्वारि मस्तिष्कयन्त्रं सङ्गणकं मानवेन इदानीं यत् कार्यं क्रियते तदधुना मस्तिष्कयन्त्रेण क्रियते। चार्ल्स बाब्बेज नामकः वैज्ञानिकः 1833 तमे वत्सरे एनं यन्त्रमाविष्कृतवान्। वर्तमानसमये मस्तिष्कयन्त्रस्यैव राज्यं वर्तते। साधनमेतत् सर्वाः समस्याः तासां समाधानानि तस्मिन् विद्यमानासु अल्पासु पेटिकासु धारयते। सङ्गणकयन्त्रे त्रयः एकं जवनिका द्वे केन्द्रप्रसारविभागः त्रीणि कुञ्जिकामण्डलं च सन्ति। द्वितीयः यन्त्रः हृदयसदृशः। एषः भागः प्रथमं सर्वाः समस्याः स्वमनसि स्थापयते। अनन्तरं सर्वासां समस्यानां कृते समाधानानि प्रयच्छते। एवं मस्तिष्कयन्त्रेण प्रभावोत्पादकरीत्या यथार्थानंशान् निसंशमध्येतुं शक्यते। सङ्गणकः व्याकरणशिक्षणे नियोजितशिक्षणं प्रोत्साहयते। विविधविषयेषु व्याकरणसम्बन्धिप्रश्नान् सङ्कलय क्रमबद्धरूपेण शिक्षयितुं साधनमिदं वर्तते। सङ्गणकद्वारा वर्णचित्रं रेखाचित्रं सूचकचित्रं साध्यं भवते। पाठशालासु तृतीयकक्षातः आरभ्य मस्तिष्कयन्त्रसम्बद्धा शिक्षा अध्यापमाना अस्ति। 5 भाषाप्रयोगशाला इदानीं भाषाध्यापनविषये अपि
क्रान्तिसमागता आदौ सामान्यविज्ञानं प्राविधिकविज्ञानम् इत्यादीनां कृते प्रयोगशाला आसन्। कौशलानि अभ्यासपूर्वकं संवर्धयितुं शक्यते। श्रवणभाषणपठनलेखनकौशलानि शास्त्रीयपद्धत्या प्रमापयितुं शक्यते। एवं मनोवैज्ञानिकपद्धत्याः भाषा प्रयोगशालायां संस्कृतमध्येतुं शक्यते। एवमितराणि दृश्यश्रव्यसाधनानि स्वयमनुभवपूर्वकं कथं संस्कृतभाषायाः कृते उपकृतानि भवन्तीति ज्ञातव्यम्। संस्कृतशिक्षणे दृश्यश्रव्यसाधनानां प्रयोगे उपयोगिनः लाभाश्च। 1. शिक्षणे नूतनत्वं भवते। 2. छात्राः अध्ययने आसक्तिं प्रदर्शयेयुः। 3. अत्यन्तकठिनान् अंशान् अत्यन्तसरलतया अध्यापयितुं शक्यते। 4. सर्वेषां छात्राणां कृते एक एव रीत्या अवधानपूर्वकं पाठयितुं शक्यते। 5. एभिसाधनैः अध्यापिता अंशाः आजीवनं स्मृतिपथे स्युः। 6. अल्पे एव समये अत्यधिकान् अंशान् अध्यापयितुं शक्यते। 7. वैज्ञानिकमार्गेण अन्धविश्वासान् दूरीकर्तुं शक्यते। 8. भ्रमप्रमादरहितं यथार्थं ज्ञानं सम्पादयितुं शक्यते। 9. विषयः रोचकः आकर्षकश्च भवते। 1.0. बालकेषु निष्क्रियताः न भवन्ते, ते भाषाध्ययने सक्रियाः भवन्ते। 1.1. सार्थकशब्दभण्डारस्य वृद्धिर्भवते। 1.2. शिक्षणं प्रभावपूर्ण भवते। 1.3. भाषायाः व्यावहारिकप्रयोगः ज्ञायते, छात्राः तस्यानुकरणे तत्पराः भवन्ते। निष्कर्षः दृश्यश्रव्योपकरणानि शिक्षणस्य साधनानि भवन्ते, न तु साध्यानि। एतदर्थं संस्कृतशिक्षणे एतेषां सदुपयोगः कर्तव्यः। संस्कृताध्यापकः दृश्यश्रव्यसाधनानामुपयोगात् पूर्वं तेषां महत्त्वं ज्ञात्वा उद्देश्यानुसारं प्रयोगं कुर्यात्। संस्कृतशिक्षणाय अपेक्षितानि चित्राणि विविधपत्रेभ्यः पत्रिकाभ्यश्च समाहरणीयानि। एतेषां प्रयोगस्य पूर्वयोजना रचनीया। संस्कृताध्यापकः विषयसम्बन्धिनं प्रस्तावं कुर्यात्। विषयस्पष्टीकरणाय विषयग्रहणस्य परीक्षणाय च अध्यापकः प्रश्नान् पृच्छेत्। आवश्यकतानुसारमेव साधनानां प्रयोगः कर्तव्यः। श्यामपटस्य प्रयोगः सरलः, सुलभश्च। अस्य प्रयोगः अत्यन्तावश्यकः, महत्त्वपूर्णश्च। संस्कृतशिक्षणे अस्य प्रयोगः अनिवार्यः स्यात्। एतेन विवरणेन ज्ञायते यत् संस्कृतशिक्षणे दृश्यश्रव्यसाधनानां प्रयोगः लाभप्रदो भवतीति।